आनि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वदरुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतवस्तु नित्रयम् रौद्रारहन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तु पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकाध्याय न पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो न ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तावत् द्वाविंशः पाठः गतपाठः प्रवृत्तः अभूत्। अस्मिन् पाठे तत्र आम्, कर्मण्यण इति सूत्रात् अस्माभिः आरम्भः कृतः। कर्मण्युपपदे धातोः अणप्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। किञ्च तत्रैव कुम्भं करोति इति कुम्भकारः इति तत्र उदाहरणं साधितं। तस्य रूपसिद्धिः विस्तरेण अस्माभिः कृता निर्मिता। ततश्च अत्र कुम्भकारः इत्यत्र उपपदसमासः भवति इति यदुक्तं मूले तदपि अस्माभिः तत्र विचारितम्। आदित्यं पश्यति इत्यादौ अनभिधानात् न भवति। कः न भवति? अण इति न भवति। अतः तत्र नाम आदित्यदर्शः इत्येवं प्रयोगाः, इत्येवम् आदयः प्रयोगाः न भवन्ति इति तत्र भाष्यानुसारी पन्थाः कश्चन अस्माभिः दृष्टः। ततः वार्तिकं पठितं। शीलिकामि भक्ष्याचरिभ्यो नः इति। कर्मण्युपपदे एतेभ्यः धातुभ्यः णप्रत्ययो भवति। टापः प्राप्त्यर्थम् अयम् णप्रत्ययः उक्तः। अतः मांसशीला, मांसकामा, मांसभक्षा, कल्याणाचारा इत्यादीनि इमानि उदाहरणानि तत्र अस्माभिः साधितानि। ततः ईक्षीक्षमिभ्याञ्च इति वार्तिकम् अस्माभिः पठितं। तत्र ईक्षधातोः क्षमधातोः च अणप्रत्ययो भवति। सुखप्रतीक्षा, बहुक्षमा इति उदाहरणद्वयम् अस्माभिः अत्र साधितम्। अत्र च उक्तं नाम तथा नाम कर्मणि उपपदे सति धातोः अण् इति प्रत्ययः भवति खलु इति कृत्वा गङ्गां धरति, भुवं धरति इति अर्थे तत्र गङ्गा धरः भूधरः इत्येवं प्रयोगः न खलु स्यात्। तत्र तु गङ्गाधारः भूधारः इत्येवं रीत्या प्रयोगौ स्यात्। तर्हि तत्र उक्तं सत्यं। यद्यपि अत्र अचोण्यणिति नाम अणि प्रत्यये परतः अचोण्यणिति इत्यनेन सूत्रेण धातोः ऋवर्णस्य स्थाने तत्र आर् इति वृद्ध्या भाव्यं। तथापि अत्र वृद्धिर्न भवति। तत्र प्रकारान्तरेण प्रयोगसिद्धिः क्रियते। यत् प्रकृते कर्म यत् अस्ति गङ्गारूपम् अथवा भूरूपं, तस्य कर्मणः शेषत्वविवक्षा क्रियते। अतः शेषत्वविवक्षया एते प्रयोगाः साध्यन्ते। शेषः नाम तत्र सम्बन्धः इत्युच्यते। अतः
तत्र सम्बन्धविवक्षया षष्ठ्यन्ततया त्रिविग्रहः उच्यते। गङ्गायाः धरः भुवः धरः धरति इति धरः इति आदौ संसाध्य ततः प्रयोगसिद्धिः क्रियते। अतः गङ्गाधरः भूधरः इत्यादयः प्रयोगाः अपि सिद्धाः भवन्ति इति अस्माभिः पठितं। ततः वावामश्च इति सूत्रं पठितम्। एभ्यः अण् प्रत्ययः स्यात्। सत्यम्, एतत् सूत्रं पठितमासीत्। कापवादः कप् प्रत्ययस्य अयमपवादः भवति। आतोनुपसर्गे कः इति अग्रिमेण सूत्रेण कप् प्रत्ययः प्राप्यमाणः भवति, सः न भवतु। एतदर्थम् एषः अपवादः पठ्यते। ततः तन्तुं वयति इति अर्थे तन्तुवायः इति अस्माभिः उदाहरणं साधितं। किञ्च धान्यं मिमीते इति अर्थे धान्यमायः इति च प्रयोगः अस्माभिः साधितः मान्यः। एतावान् विशेषः अस्मिन् पाठे प्रवृत्तः। अयं च विशेषः अस्माकं क्रमे तत्र क्षन्तते, एषः च पाठः अस्माकं क्रमे द्वाविंशः पाठः प्रवृत्तः अभूत्। अधुना अस्मत्क्रमे पूर्वकृतन्तप्रकरणस्यास्य त्रयोविंशः पाठः अत्र आरब्धो भवति इति। आम्, तर्हि प्रकृते अग्रिमं सूत्रं वयम् आरभामहे। क्षणमेकम्। सूत्रं भवति अग्रे। आतोनुपसर्गे कः इति। तत्र आतः इति पञ्चम्यन्तं पदं भवति। अनुपसर्गे इति च सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं। कः इति तु प्रथमान्तं पदं भवति। कर्मण्यण इत्यतः कर्मणि इति अनुवर्तते। किञ्च धातोः प्रत्ययः परश्च, एते अधिकाराः अत्र सम्बद्धाः भवन्ति। अ, तत्र धातोः एतस्य विशेषणं भवति आतः। अस्मिन् सूत्रे विद्यमानम् आतः इति पदं धातोः इत्यस्य विशेषणं भवति। तेन किं भवति? तेन अत्र तदन्तविधिर्जायते। अतः तत्र येन विधिस्तदन्तस्य इत्यनेन आदन्तात् इति अर्थः लभ्यते। अतः पश्यन्तु, आदन्तात् धातोः नाम तादृशः धातुः यः धातुः आकारान्तः भवति, तस्मात् धातोः अनुपसर्गात्। किञ्च सः अनुपसर्गोऽपि भवेत्, तत् अत्रैव उक्तं वर्तते अनुपसर्गे इति। हम्म? तत्र अविद्यमानः उपसर्गः यस्य धातोः, तादृशः धातुः अनुपसर्गः धातुः। अथवा सप्तम्यन्ततया स्वीकृतं चेत् तर्हि न उपसर्गः अनुपसर्गः तस्मिन् अनुपसर्गे सति। एवं रीत्या अ, तत्र विषयसप्तमी अपि अत्र स्वीकर्तुं शक्यते। विषयसप्तम्यन्तपरतया अत्र विग्रहः ग्राह्यः भवति। अग्रे पश्यन्तु। तर्हि सूत्रार्थः ज्ञातः खलु। आदन्तात् धातोः अनुपसर्गात् नाम उपसर्गः न स्यात्। कर्मणि उपपदे सति कः प्रत्ययः स्यात् नाम क इति प्रत्ययः भवति। यद्यपि किम् इति शब्दस्य पुल्लिङ्गे प्रथमाविभक्तेः एकवचने अपि कः इति प्रयोगः भवति, परन्तु अत्र तथा नास्ति। अत्र तु क
इति कश्चन प्रत्ययविशेषः विवक्षितः अस्ति। अतः अ, तस्य च ककारस्य इतसंज्ञा भवति, अकारः एव अवशिष्टः भवति। आम्। उदाहरणं साधनीयम् अस्ति गोदः। तत्र मध्ये प्रक्रियायाम् अपेक्षितं सूत्रम् अत्र उक्तवान् अस्ति। तत्र आतोलोपः इति एतत् सूत्रं शब्दाधिकारे पठितं भवति। अस्तु, कुत्र अस्य अपेक्षा भविष्यति तदपि वयं द्रक्ष्यामः, परन्तु ततः पूर्वं गोद इति यः प्रयोगः वर्तते अस्य प्रयोगस्य रूपसिद्धेः आरम्भं कुर्मः। तर्हि गोदः इत्यस्य विग्रहः गां ददाति इति गोदः इति भवति। नाम यः गोः दाता भवति, यः कोऽपि कुत्रचित् तस्य गोः दानं करोति कस्यचित् कृते प्रददाति यः, तर्हि गो गाम् इति द्वितीयान्ते उपपदे सति आकारान्तः यः अत्र धातुः भवति सः भवति दा इति। अतः गो दा इत्यवस्थायां कप् प्रत्ययः भवति केन? आतो अनुपसर्गे कः? गो इति यः अस्ति उपपदभूतः अत्र सः अनुपसर्गभूतः भवति, उपसर्गः नास्ति, सः उपसर्गभिन्नः अस्ति। अतः कप् प्रत्ययः भवति, स्थितिः जायते गोदा क इति अवस्थायां। क एतस्य ककारस्य लशक्व तद्धिते इत्यनेन इतसंज्ञा भवति, अवशिष्यते अ। तदनन्तरम् आतोलोपः इत्यनेन सूत्रेण आकारान्तस्य भस्य धातोः लोपः भवति इति तस्य सूत्रस्य अर्थः भवति। अतः आतोलोपः इत्यनेन दा इत्यत्र विद्यमानस्य आकारस्य लोपः जायते। अतः गो द आ अर्थात् प्रत्ययस्य आकारः तु तिष्ठत्येव गोद, ततः सुप्रत्यये विभक्तिकार्ये च कृते गोदः इति प्रयोगः सिद्धः भवति मान्यः। समीचीनम्। एतद् एकम् उदाहरणं, सूत्रं, सूत्रार्थः च सर्वं स्पष्टम् अस्ति वा मान्यः? आम् आचार्य। अस्तु, अग्रिमम् उदाहरणं पश्यामि। पार्ष्णित्रम् इति अस्ति। तर्हि अत्र विग्रहः यः क्रियते सः भवति पार्ष्णिं त्रायते। अत्र त्रयीं पालने क्षन्तव्यं, त्रयीं पालने इति धातुः भवति। प्रायः सः दिवादिगणीयः धातुः इति चिन्तयामि, पश्यामः। त्रयीं पालने ङित्वात् तत्र एतद् भवति आत्मनेपदित्वं भवति। भुवादि भुवादि आमां सत्यम्। अस्तु, त्रयी, हा, शपि सति आयादेशः भवति। सम्यक् सम्यक्, एवमेव खलु वर्तमाने लट् त्रयी, त्रयी टितात्मनेपदानां सत्यं। शप्रत्यये परतः आयादेशः भवति। हा, मया य इति दृष्ट्वा भ्रमः प्राप्तः यत् कदाचित् दैवादिकः वा एषः धातुः न, भुवादिगणस्थः एव अस्ति। त्रायते, त्रायेते, त्रायन्ते इत्यादीनि रूपाणि अत्र भवन्ति कर्तरि। आम्, तर्हि अत्र पश्यन्तु, पार्ष्णिं त्रायते। पार्ष्णि तत्र पादस्य मूलभागः भवति। पादाग्रभागः एकः भवति, पादमध्यभागः एकः भवति, पादमूलभागः एकः भवति अधस्तात्। पादतले, पादतलं यद् भवति खलु, तस्य मूलभागः यः भवति सः पार्ष्णिः इत्युच्यते। तत्र भवता अवगतं स्यात् वा इति, अन्यथा क्षणमेकम्। इमीस् एडि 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 इति वदन्ति हिन्द्या, एडि।
हम्म, चित्- आम् अधुना दर्शयामि, पश्यतु। हम्म, हा, हा। एतानि चित्राणि पश्यति खलु भवान् महोदय, एतत् पश्यतु। एषः भागः दृश्यते। आम् आम् आचार्य। आम्, एषः तमिळ् भा भागः। तमिळ् तमिळ् भाषायां कुदिकाल् इति कुदिकालु। वयं अच्छा अच्छा अच्छा। वदामि। हाँ, हिन्द्याम् एडी वदन्ति, संस्कृतेन पार्ष्णि इति उच्यते, अस्तु। पार्ष्णि। अस्तु। आ, तत्रैव गच्छामः पुस्तकं प्रति। तर्हि पार्ष्णिं त्रायते नाम, पार्ष्णिः अस्ति यः तस्य रक्षां करोति। पार्ष्णिशब्दः पुल्लिङ्गे एव अस्ति वा इति एकवारं कोशं पश्यामि, क्षणमेकम्। प्रायः इति स्मरामि, तथापि कोशः एव प्रमाणं द्रष्टव्यम्। पाणि पुल्लिङ्गे अपि अस्ति, स्त्रीलिङ्गे अपि अस्ति, भवतु नाम। पादाग्र आ, पादाग्र पादमूलभागविशेषः अस्तु। तर्हि पार्ष्णिः यः भवति, तं पार्ष्णिं यः त्रायते अथवा यत् त्रायते तत् पार्ष्णित्रं भवति। तर्हि पार्ष्णि इति कर्मण्युपपदे त्रै इति धातोः अ, अत्र प्रत्ययः करणीयः। ततः पूर्वम् आदे च उपदेशेषिति इत्यनेन सूत्रेण त्रै इत्यत्र विद्यमानस्य ऐकारस्य आकारादेशः भवति। पार्ष्णि त्रा, प्रत्ययः क प्रत्ययः क्रियते, पार्ष्णि त्रा क। सम्यक्। ततः क एतस्य अवशिष्यते, आतोलोपि इति च इत्यनेन सूत्रेण त्रा इत्यत्र विद्यमानस्य आकारस्य लोपः भवति। पार्ष्णि तृ अ मेलयामः चेत् पार्षणित्र, ततः विभक्तिकारे कृते सति पार्षणित्रम् इति रूपम् अत्र सिद्धं भवति। एतत् रूपं नपुंसकलिङ्गे एव भवति नपुंसकलिङ्गे, आचार्य। नपुंसकलिङ्गे नाम तादृशं तादृशः पदार्थविशेषः न न एतद् विशेषनिघ्नं भवितुमर्हति। यथा येन पार्ष्णेः रक्षा भवति, पालनं, पालनं रक्षणं, त्राणं, सः यदि पुल्लिङ्गे तर्हि पार्ष्णित्रः इत्यपि भवितुमर्हति। यथा उदाहरणाय कदाचित् पार्ष्णिः तत्र धूलियुक्ते स्थले कार्यं कृत्वा पार्ष्णिभागः विदीर्णः भवति केषाञ्चन, तत्र क्राक्स् आगच्छन्ति। तदा वयं तत्र गृहे एव औषधैः निर्मितं लेपविशेषं लिम्पामः। लेपः, किमपि बाम् अथवा किमपि ट्यूब् अथवा किमपि तादृशं तत्र लिम्पामः। तर्हि सः लेपः यदि पुल्लिङ्गे अस्ति तर्हि सः लेपः पार्षणित्रः भवितुमर्हति। हम्म। उपानत् इति पदं प्रयुज्यते तत्र पादरक्षार्थे, तर्हि स्त्रीलिङ्गे भवति, तर्हि सा उपानत् पार्षणित्रा भवितुमर्हति। अथवा सा पादरक्षा पार्षणित्रा भवितुमर्हति। अथवा तत् वस्त्रं पार्षणित्रं भवितुमर्हति। अथवा तत् औषधं पार्षणित्रं भवितुम् अर्हति। एवमत्र प्रयोगविवेकः करणीयः। यतः कृदन्ताः अपि विशेषनिघ्नतां भजन्ते खलु, यत्र विशेषण कर्मणि प्रत्ययः कृतः भवति तत्र।
एवं खलु महोदय? आम् आम् आचार्य, आम् अवगतम् आचार्य। अस्तु। अग्रे कथयति अनुपसर्गे किं गोसन्दायः इति। तत्र उपसर्गः यदि अस्ति धातोः पूर्व, उपपदं तु यत्किमपि भवतु, परन्तु धातोः पूर्वं यदि उपसर्गः अस्ति तदा कप् प्रत्ययः न भविष्यति, तदा तु अत्र सम् इति उपसर्गः अस्ति। एवमेव, तदा तु तत्र कर्मण्यण् इत्यनेन अण् एव भवति इति अभिप्रायः। तर्हि तत्र गां सन्ददाति नाम सम्यक्तया ददाति, अत्र सम् इति उपसर्गस्य प्रयोगः अस्ति। इति अर्थे यद्यपि धातुः अत्र आकारान्तः एव, तथापि उपसर्गपूर्वकत्वम् अस्य धातोः अस्ति इति कारणतः अत्र कप् प्रत्ययः न भवति, अपि तु कर्मण्यण इत्यनेन अण् प्रत्ययः एव भवति। अतः गो समु दा अण् आतो युक्तिन् कृतोः इत्यनेन युक् आगमः भवति। गो समु दा य अ, ततः सम् इत्यत्र मकारस्य मूनुस्वारः इत्यनेन अनुस्वारः, अनुस्वारस्य यै परसवर्णः इत्यनेन च नकारः भवति। सन्दाय विभक्तिकार्ये कृते सन्दायः इति प्रयोगः सिद्धः भवति। सम्यक्। ततः आम् आचार्य। अग्रे कथयति, अग्रे अत्र वार्तिकमस्ति। कविधौ सर्वत्र सम्प्रसारणिभ्यो डः इति अस्ति। नाम वार्तिकस्य अर्थः द्रष्टव्यः, ततः पूर्वमस्य वार्तिकस्य पदच्छेदमपि पश्यामः। कविधौ कस्य विधिः, कविधिः, हम्म, ततः हाँ, कस्य कस्य क नाम क इति प्रत्ययस्य इत्यर्थः। कस्य विधिः कविधिः तस्मिन् कविधौ सप्तम्यन्तं भवति। सर्वत्र एतत् अव्ययपदं भवति। सम्प्रसारणिभ्यः, सम्प्रसारणम् अस्य अस्ति इति सम्प्रसारणी मतुबर्थे इनि प्रत्ययः भवति। अत इनिठनौ इत्यनेन, अतः नकारान्तः शब्दः सिद्धः भवति सम्प्रसारणिन् इति। ततः तेभ्यः सम्प्रसारणिभ्यः नाम बहुवचन द्विवचन सम्प्रसारिणौ बहुवचन सम्प्रसारिणः इति प्रथमायां रूपाणि भवन्ति। पञ्चमी विभक्तौ बहुवचने सम्प्रसारणिभ्यः, सम्प्रसारणं च किं भवति इति इज्ञणः सम्प्रसारणम् इति पूर्वं पठितं भवति। डः नाम डप् प्रत्ययः भवति इति। तर्हि वार्तिकस्य कः अर्थः? वार्तिकस्य अर्थः भवति नाम सर्वत्र, सर्वत्र इत्यनेन सर्वत्र नाम के सर्वे अत्र ग्राह्याः, यत्र एतत् कार्यं भवति तद् अचिरेण स्पष्टं भविष्यति, नाम तद् अग्रे विचारयिष्यते मूले एव। तर्हि सर्वत्र कप्रत्ययविधौ नाम कप्रत्ययस्य विधौ कर्तव्ये सर्वत्रापि सम्प्रसारिणिनः सन्ति ये धातवः, अर्थात् सम्प्रसारणार्हाः सन्ति ये धातवः, येषु धातेषु धातुषु कस्यचित् यणवर्णस्य स्थाने सम्प्रसारणं जायमानं भवति इक् रूपेण, इज्ञणः सम्प्रसारणं। तादृशेभ्यः धातुभ्यः
डप् प्रत्ययः वक्तव्यः। हम्म, तत्र कप् प्रत्ययः न वक्तव्यः। सः धातुः आकारान्तः अस्ति चेदपि तत्र कप् प्रत्ययः न भविष्यति। तत्र तु डप् प्रत्ययः एव भविष्यति इति अस्य अर्थः अत्र अवगन्तव्यः मान्यः। इदानीम् उदाहरणानि पश्यामः, उदाहरणेषु अत्र विचारं कुर्मः। आ, तत्र उदाह्रियते ब्रह्म जिनाति इति ब्रह्मज्यः इति अस्ति। पश्यन्तु, अत्र किञ्चित् ब्रह्म इत्येव अस्ति। अग्रे गच्छामः चेत् ब्रह्म जिनाति इति ब्रह्मज्यः। अ, जिनाति इत्यत्र धातुः भवति ज्या वयो हानौ। अस्य किञ्चित् दर्शनं कारयामि, पश्यन्तु। अत्र पश्य, ज्या वयो हानौ, टु बिकम् ओल्ड इत्यादि अर्थः। टु डेसि डिके, न ज्ञायते कथमुच्चारणम्। अस्तु, एतादृशाः एते अर्थाः अस्य सन्ति। अकर्मकः एव एतद् वर्तते, परन्तु कदाचित् अस्य अर्थान्तरम् अत्र स्वीकृतं स्यात्। अतः एषः सकर्मकः धातुः अपि अस्ति इति वक्तुं शक्यते। एकवारं कोशे अपि पश्यामः, ब्रह्मज्ञ शब्दः कस्मिन् अर्थे प्रयुक्तः इति। ब्रह्मज्ञः, ब्रह्मज्ञः इति अस्ति। ब्रह्मज्ञः, ब्रह्मज्यः इति तु शब्दकल्पद्रुमे तु नास्ति। वाचस्पत्ये पश्यामि, ब्रह्मज्ञः नास्ति। अस्तु, तर्हि द्रष्टव्यं, यतोहि ज्या धातुः तु एषः एव अस्ति। कः? वयो हानौ इत्येव धातुः अस्ति। परन्तु अस्य अकर्मकत्वं दृश्यते। अकर्मकत्वं यदि अस्ति तर्हि ब्रह्मशब्दः अत्र कर्म कर्मत्वेन प्रयुज्यते। तर्हि अहम् एवमत्र अनुमिनोमि, यतः अकर्मकाः अपि धातवः सकर्मकाः जायन्ते अर्थान्तरत्वात्, नाम तत्र कश्चन अन्यः अर्थः ग्राह्यः भवति। तर्हि वयोहानिः इति अर्थं विहाय अत्र कः अन्यः अर्थः स्वीकर्तुं शक्यते? तदर्थं तु वाङ्मये तत्र प्रयोगः एव प्रमाणं भवेत्। अतः द्रष्टव्यं, तथापि वयं रूपसिद्धिं कृत्वा करिष्यामः एव। रूपसिद्धिं कृत्वा अग्रे गच्छामः। अस्तु, तर्हि ब्रह्म जिनाति इति विग्रहः मूले एव कृतः अस्ति। अत्र ब्रह्मन् अम् इति उपपदे सति ज्या धातोः तत्र प्रत्ययः भवति डप् प्रत्ययः। अपि च मान्याः, एषः ज्या धातुः सम्प्रसारणी भवति। अत्रैव सम्प्रसारणम् अपेक्षितम् इति नास्ति, इति नोच्यते वार्तिके। कुत्रचिद् वा तस्य सम्प्रसारणं जायमानं स्यात्, तावदेव। हम्म? यथा ज्या धातोः सम्प्रसारणं प्रसिद्धम् अस्ति, तदपि किञ्चित् दर्शयामि। तत्र पश्यन्तु, एकं सूत्रमस्ति, ग्रहीज्या। पश्यन्तु, द्वितीयमेव अस्ति। ग्रहीज्या वै व्यधिवष्टि विचति वृश्चति पृच्छति भृच्छतीनाम् इति च। एतेन सूत्रेण सम्प्रसारणं भवति।
जे जीयते, जीनः, जीनवान् इत्यादीनि उदाहरणानि अत्र सिद्ध्यन्ति। हम्म? अतः एषः धातुः प्रसिद्धः सम्प्रसारणी अस्ति, नाम अस्य सम्प्रसारणं भवति। क्वचिद् वा भवतु, अत्र उदाहरणे सम्प्रसारणम् अपेक्षितमिति नास्ति। अन्येषु निमित्तेषु सत्सु अन्यत्र क्वचिद् वा सम्प्रसारणं भवतु। अतः सम्प्रसारिणी एषः धातुः अस्ति, अतः कारणात् आकारान्तः अस्ति चेदपि अत्र आतोनुपसर्गे कः इत्यनेन कः प्रत्ययः न जातः, अपि तु एतेन वार्तिकेन सर्वत्र सम्प्रसारणिभ्यो डः इति वार्तिकेन अत्र आ, डप् प्रत्ययः एव भवति। अतः ब्रह्म ब्रह्मन् नकारान्तः सः शब्दः ब्रह्मन् ज्या ड, डकारस्य चुटु इत्यनेन इति संज्ञा भवति, अ इति अवशिष्यते। ततः ब्रह्मन् ज्या अ इति अवस्थायां ज्या इत्यत्र विद्यमानस्य आकारस्य टेः इत्यनेन लोपः भवति। ब्रह्मन् जि य अ, ब्रह्मन् ज्य, ततः नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्यापि लोपः भवति। ब्रह्मज्यः, ततः विभक्तिकार्ये कृते सति ब्रह्मज्यः इति प्रयोगः सिद्धः भवति। समीचीनम् इति कश्चन विशेषः। अवगतं वा मान्यः उदाहरणम्? आमाचार्य। अस्तु, तर्हि अग्रे पश्यन्तु। वार्तिके सर्वत्र इत्युक्तं खलु, तत् किमर्थम् उक्तं तद् विचार्यते। हम्म? कथयति, सर्वत्र ग्रहणात् आतश्चोपसर्गे इति। नाम वस्तुतः कप्रत्ययविषये तत्र एकः निर्बन्धः कृतः। आतः अनुपसर्गे कः इत्युक्तं खलु। नाम आकारान्तात् धातोः कप्रत्ययः भविष्यति तदा एव यदि तत्र कप्रत्ययः क्षन्तव्य, यदि तत्र उपसर्गः नास्ति इत्युक्तम्। सम्यक्। परन्तु अत्र तु सर्वत्र इत्यनेन इत्यस्य तत्र इत्यनेन ग्रहणे कृते सति तत्र उपसर्गः अस्ति चेदपि, उपसर्गः नास्ति चेदपि डप्रत्ययः भविष्यति एव सम्प्रसार सम्प्रसारणिनः धातुः। नाम सम्प्रसारिणी अथवा सम्प्रसारणार्थः अस्ति यः धातोः, तस्मात्। सम्यक्। अतः प्रकृते सर्वत्र इत्यनेन एतदेव ग्राह्यम्। अत्र पश्यन्तु, उपसर्गः उपपदभूतः भवतु अथवा न भवतु तावदेव। अतः ब्रह्मज्यः इत्यत्र तु उपसर्गः उपपदभूतः नास्ति, तत्र तु ब्रह्मन् इति शब्दः अस्ति। अतः वार्तिक सर्वत्र ग्रहण सामर्थ्यात् यदा उपसर्गः भवति, न भवति नाम सर्वत्र, सर्वत्र इत्यनेन तदेव उपसर्गपूर्वकत्वमपि गृह्यते, उपसर्गाभावः अपि गृह्यते। अन्यत् किमपि उपसर्गभिन्नम् उपपदम् अत्र अपि गृह्यते। अतः उपसर्गे सत्यपि अनुपसर्गे सत्यपि धातोः, कीदृशात् धातोः, सम्प्रसारणार्हात् धातोः डप् प्रत्ययः भवत्येव इति भावः। तर्हि तत्र उदाह्रियते आह्वः इति, हम्म, प्रह्वः इति च। तर्हि तत्र आ इति उपसर्गः भवति।
तस्मात् ह्वी ह्वी इति धातुः भवति। कः धातुः भवति? ह्वी। आह्वानार्थकः धातुः अस्ति खलु, तस्य ह्वे इति अवशिष्यते। समीचीनं। तस्य ह्वे इत्यस्य स्थाने तदेव आदेच उपदेशेष इत्यनेन आत्वं भवति। तर्हि आ ह्वा ड ड एतस्य अवशिष्यते आह्वा अ यस्य क्षन्तव्य टेः इत्यनेन सूत्रेण ह्वा इत्यत्र विद्यमानस्य आकारस्य लोपः भवति। अतः आह्व अ ततः मेलनेन आह्वः इति रूपं सिद्धं भवति। आह्वः अर्थात् नाम, संज्ञा। हम्म, इति अर्थः अपि कोशेषु दृश्यते। यतः भवतः आह्वः कः, भवतः नाम किम् इत्यपि अर्थः दृश्यते। एवमेव प्रह्वः, अत्रापि प्र इति उपसर्गपूर्वकात् ह्वे इति धातोः पूर्ववदेव प्रत्ययः द्रष्टव्यः। प्रह्वः एतस्य अर्थः भवति नम्रः, विनम्रः। क्वचित् कोशे अस्य अर्थः आसक्तिः इत्यपि दृश्यते कल्पद्रुमादिषु। अतः अत्रापि सर्वत्र ग्रहणात् उपसर्गः अस्ति चेदपि डप् प्रत्यये सति प्रह्वः इति रूपं साधयितुं शक्यते इति भावः। मान्यः स्पष्टं वा? स्पष्टमाचार्य अत्र ह्वेत् धातु भवान् उक्तवान् खलु आम् तद् सम्प्रसारिणी वा? आमां हे ह्वः सम्प्रसारणं सूत्रमेव अस्ति तत्र, पश्यतु। अस्तु अच्छा। अत्र सम्प्रसारिणी एव अस्ति, पश्यतु, प्रसिद्धमस्ति। ओहो, एतत् सूत्रपाठः अस्ति, धातुपाठः अस्ति। वः सम्प्रसारणम् अत्र पश्यतु। ह्वः सम्प्रसारणम् इति एकं, ह्वः सम्प्रसारणं च न्यभ्युपविशु स्थलद्वये विशेषेण सम्प्रसारणम् उक्तम् अस्ति। अपि च ग्रहीज्या वै यदि इति च ग्रहीज्या वै व्यधि न, अत्र नास्ति। वचि स्वपि यजादीनां इति प्रायः तत्रापि अन्तर्भावः भवति वा इति अस्ति। सम्प्रसारणी एव अस्ति विषयः। एष विषयः तु दृढः अस्ति। सम्यक् महोदय। आम् आम् आचार्य। अस्तु, इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्रे सूत्रं भवति सुपिस्थः इति। हा, तत्र सुपि इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। स्थः इति तत्र पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। यथा विश्वपा इति आकारान्तः शब्दः भवति खलु, विश्वं पाति इत्यर्थः। तस्य विश्वपा इति शब्दस्य पञ्चमी विभक्तेः एकवचने विश्वपः इति रूपं यथा भवति, तद्वत् प्रकृतेऽपि स्थः इति पञ्चम्यन्तं रूपं भवति। स्था इति धातुः अत्र विवक्षितः अस्ति। ष्ठागतिनिवृत्तौ इति धातुः भवति। तत्र धात्वादेशः सः इति कुर्मः चेत् स्था इति रूपेण धातुः लभ्यते। नाम षकारस्य सकारादेशं यदि कुर्मः तर्हि। ततः वस्तुतः सूत्रस्य अत्र समग्रः अर्थः यदि करणीयः तर्हि तदेव अत्र आदौ तु अनुवृत्तिविचारः करणीयः। आतोनुपसर्गे कः इत्यतः कः इत्यनुवर्तते, धातोः प्रत्ययः परश्च। एते च त्रयः अधिकाराः अत्र सम्बध्यन्ते। ततः वस्तुतः सूत्रस्य अर्थः भवति अनुपसर्गे इत्यपि अनुवर्तते। मान्य
आतोनुपसर्गे कः इत्यतः अनुपसर्गे इत्यपि अनुवर्तते। तर्हि सुपिस्थः इति केवलं सूत्रमेव सूत्रं दृष्ट्वा सूत्रार्थं शृण्वन्तु। सद्यः अत्र मूले यः विचारः अग्रे कृतः अस्ति तत् त्यज्यताम्। अस्य अर्थः भविष्यति उपसर्गभिन्ने सुबन्ते उपपदे सुपि इत्यनेन सुबन्तं गृह्यते। सुबन्ते उपपदे सति यः आकारान्तः धातुः अस्ति तस्मात् धातोः कप् प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः वस्तुतः अस्ति। परन्तु अत्र कौमुद्याम् अथवा अन्यत्रापि विशिष्टं किञ्चन प्रयोजनं पुरस्कृत्य सूत्रस्य योगविभागः कृतः अस्ति अथवा योगविभागः कृतः अस्ति। योगः नाम सूत्रं, विभागः नाम पृथक्करणं। नाम अत्र सूत्रद्वयं निर्मितम् अस्ति। अष्टाध्याय्यां तु सूत्रमेकमेव दृश्यते सुपिस्थः, परन्तु लक्ष्यानुरोधेन सूत्रद्वयं किमर्थं कृतम् अस्ति, योगविभागः किमर्थः कृतः अस्ति इति चेत् इतः पूर्वं कौमुद्यां बहुत्र ग्रन्थकारः भाष्यसम्मतं भाष्यसम्मतस्य योगविभागस्य महिमानम् अवोचत्। तत्र तत्र एतेन उक्तम् अस्ति यत् योगविभागः इष्टसिद्ध्यर्थपरकः भवति, अर्थात् इष्टस्य साधनाय भवति। इष्टानां प्रयोगाणां साधनाय योगविभागः भवति। अत्रापि तादृशीरेव स्थितिः अस्ति। नाम किमपि किञ्चन इष्टप्रयोगाः साधनीयाः वर्तन्ते, अतः योगविभागः आरब्धः अस्ति। तदेव सूत्रद्वयं क्रियते। एकं सूत्रं सुपि, अपरं सूत्रं स्थः। सुपि इति योगो विभज्यते इत्युक्त्वा तर्हि सुपि इति प्रथमस्य सूत्रस्य अर्थः उच्यते। कः? सुप्युपपदे आदन्तात् कः स्यात्, तावदेव समाप्तः विषयः। तर्हि एवं रीत्या अर्थकरणे प्रथमे सूत्रे स्था धातोः अपेक्षा न भवति। यतः स्था धातुः पृथक् कृतः खलु, इदानीं तत्तु अन्यत् सूत्रं जातम् अस्ति। यतः सुबन्ते उपपदे सति अन्ये बहवः धातवः आकारान्तः सन्ति, येभ्यः धातुभ्यः कप् प्रत्ययः अपेक्षितः अस्ति। अतः एषः योगविभागः कृतः। यदि योगविभागः न क्रियेत तर्हि सुबन्ते उपपदे सति आकारान्तात् धातोः एव कप् प्रत्ययः स्यात्। अन्ये ये अवशिष्टाः आकारान्ताः धातवः, येभ्यः धातुभ्यः सुबन्ते उपपदे सति कप् प्रत्ययः दृश्यते, तेभ्यः कप् प्रत्ययः नैव उपपदे तत्र उपपद्येत। तस्य उत्पत्तिः उपपत्तिः वा न स्यात्, व्युत्पत्तिः न स्यात्। अतः एवं रीत्या लक्ष्यानुरोधेन एषः योगविभागः कृतः अस्ति। तर्हि तादृशानि उदाहरणानि कानि कानि भवितुमर्हन्ति? यत्र सुबन्ते उपपदे सति स्था धातु भिन्नः आकारान्तः, तत्र धातोः आकारान्तात् धातोः कप् प्रत्ययः स्यात्। तत्र उदाहृत्य दर्शयति। किं? द्वाभ्यां पिबति इति द्विपः इति। सम्यक्। तत्र द्विपः इति भूभागक्षेत्रविशेषः अपि भवति, यस्य स्थलद्वयात् एकपक्षात् अपि अपरपक्षात् अपि जलं भवति। सः भूभागविशेषः पक्षद्वयादपि जलस्य पानं नाम सेवनं नाम ग्रहणं करोति इति अर्थः।
अपरः अर्थः भवति गजः अथवा हस्ती। सः द्वाभ्यां पिबति नाम, तर्हि तत्र द्वौ कौ याभ्यां पिबति इति चेत् तस्य एका शुण्डा भवति। शुण्डा, बृहद् नासिका भवति खलु गजस्य, सा शुण्डा इत्युच्यते। आम् आचार्य। हिन्द्यां सूण्ड् इति वदन्ति, सूण्ड्, शुण्डातः एव अत्र विकृतं जातमस्ति। तत्र छिद्रद्वयं भवति, शुण्डायां छिद्रद्वयं भवति पुरतः, तत्र बहु बलं भवति, तत्र से बहु बलं शुण्डायां भवति। सर्वाणि कार्याणि शुण्डातः एव करोति, स्वकीयं स्नानं वा, आहारः वा, जलपानं वा, कस्यचित् ताडनं मारणं वा, वस्तुनः उत्थापनं वा, तस्य एकप्रकारेण हस्तः एव भवति सः, अतः सः हस्ती इत्युच्यते। अतः ताभ्यां द्वाभ्यां शुण्डमुखाभ्यां, शुण्डायाः मुखद्वयम् अस्ति, ताभ्यां द्वाभ्यां पिबति सः, पानं करोति, जलमपि शुण्डायां सम्यक् पूरयित्वा ततः मुखे स्थापयति, पिबति। अतः तादृशः गजः द्विपः भवति। तर्हि अत्र द्वाभ्याम् इति सुबन्ते उपपदे द्विभ्याम् इति द्वि इति उपपदे सति पा धातु, पिबति इत्यत्र धातुः भवति पा। पा इत्यस्मात् धातोः ख कप्रत्ययो प्रत्यय। भवति। द्वि पा क, आतोलोपेटि च इत्यनेन पकारोत्तरवर्तिनः आकारस्य लोपः, द्विप अ द्विप, ततः सुप्रत्ययः ऋतुविसर्गादिकं कृत्वा द्विपः इति प्रयोगः सिद्धः भवति इति योगविभागस्य एकं प्रयोजनं। यदि सुपिस्थः इति एकमेव सूत्रं स्यात् तर्हि तु कदापि पाधातोः कप्रत्ययः न स्यात्। सुबन्ते उपपदे सति सुबन्तम् अत्र द्वाभ्याम् इति अस्ति, यतः तस्य अन्ते भ्याम् इति सुप् अस्ति। उदाहरणद्वयम् इतोपि प्रदर्शयति। समस्थः, स्थः, समस्थः इति प्रयोगे स्था यत् दृश्यमानमस्ति सः स्था इति धातुरेव, परन्तु विग्रहः कथम्? समे तिष्ठति इति समस्थः, यदा इदानीं नाम सूत्रार्थः कृतः खलु, यत् प्रकृते सर्वेभ्यः अपि आकारान्तेभ्यः धातुभ्यः कप् प्रत्ययः भविष्यति सुबन्ते उपपदे, तर्हि तत्र स्था धातुः अपि अन्तर्भवत्येव खलु। तर्हि अधुनैव भवतां मनसि प्रश्नः उत्पन्नः स्यात्, स्था धातुः यदि अन्तर्भवति तर्हि द्वितीयं यत् सूत्रमस्ति स्थः, तस्य किं प्रयोजनम् इति चेत् तस्य प्रयोजनम् अग्रे अचिरेण ज्ञास्यते, तदग्रे वयं श्रोष्यामः। प्रश्नः यः उद्भूतः मनसि सः सद्यः भवतु मनसः एकस्मिन् कोणे। तर्हि समे तिष्ठति इति समस्थः भवति। समे इति सप्तम्यन्ते उपपदे सति सम ङि स्था इति धातोः कप्रत्ययो भवति। क एतस्य अवशिष्यते, पूर्ववदेव सम आतोलोपीठि च इत्यादिकं कृत्वा सम स्थ असमस्थ विभक्तिकार्ये कृते समस्थः इति भवति। एवमेव विषमे तिष्ठति इति विषमस्थः इति प्रयोगः सिद्धः भवति। अनन्तरं कथयति ततः स्थ, अर्थात् द्वितीयं सूत्रम् अत्र क्रियते। अत्र किञ्चित् टैपो जातमस्ति, विसर्गः योजनीयः, ततः स्थः नाम द्वितीयं स्थः इति सूत्रं क्रियते। तर्हि तस्य सूत्रस्य कः अर्थः भविष्यति? द्वितीयं यत् सूत्रम् अस्ति
तत्र सुपि एतस्य अनुवृत्तिः तु भविष्यति भवत्येव इति अस्ति। तथा अर्थः भविष्यति सुपि तिष्ठतेः कः स्यात् इत्यस्ति। नाम सुबन्ते उपपदे सति तिष्ठतेः अर्थात् स्था धातोः ष्टिपानिर्देशः कृतः अस्ति एष तिष्ठतेः अर्थात् स्था धातोः हम्म, कप् प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भविष्यति। सम्यक्। तर्हि तदेव अत्र सः एव अत्र विषयः उपस्थितः भवति। या शङ्का अधुनैव अस्माकं बुद्धौ जाता नाम सुप्युपपदे स्थाधातोः कप्रत्ययः तु सुपि इति एतावता सूत्रेणैव सिद्धः भवति खलु। अतः किमर्थं पृथक्तया योगविभागेन सूत्रकल्पना करणीया, किमर्थं पुनः सुपि इति सूत्रम् आरब्धव्यम्, व्यर्थं खलु स्यात् इति चेत् व्यर्थं न भवति। सूत्रस्य अयम् आरम्भः नाम सुपि इति विभक्तस्य सूत्रस्य आरम्भः कञ्चन नियमम् अत्र ज्ञापयति। सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। तर्हि सः कः नियमः इति चेत् अत्र पश्यन्तु आरम्भसामर्थ्यात् भावे हम्म, नाम सुबन्ते उपपदे सति स्था धातोः कप् प्रत्ययः क्वचित् भावे अपि भविष्यति इति भावः। इदानीं समस्थः विषमस्थः इत्यत्र यः कप् प्रत्ययः कृतः सः तु कर्तृर्थे अस्ति, कर्तरी कृत् इत्युक्तत्वात्। परन्तु क्वचित् भावे अपि भविष्यति, आरम्भसामर्थ्यात् भावे इति। भावः नाम क्षन्तव्यं, भावः नाम क्रिया। आखूनाम् उत्थानम् आखूत्थः, आखू भवति मूषकः, चूहा इति हिन्द्यां वदन्ति। तेषाम् आखूनाम् उत्थानम्, उत्थानं नाम तेषाम् उत्थितिः अथवा सुप्ताः आसन् उत्थिताः अधुना छिद्रं कर्तुं क्वचित् गृहं गत्वा नाशयितुं सर्वेपि उद्युक्ताः सन्ति आखवः। अतः तादृशानाम् आखूनाम् उत्थानम् आखूत्थः भवति। तर्हि आखूनाम् इति उपपदे सति सुबन्ते उपपदे सति उद् उपसर्गपूर्वकात् स्था धातोः कप् प्रत्ययः भवति, थ इति अवशिष्यते, स्थ इति जायते। उद् स्थः, उद् स्थः एतदनन्तरम् उदस्थास्तम्भोः पूर्वस्य अनेन सूत्रेण स्था इत्यस्य सकारस्य पूर्वसवर्णत्वं भवति थकारः। झरो झरि सवर्णेन लोपः भवति, यस्मिन् पक्षे लोपः न भवति तस्मिन् पक्षे खरिचैतन्येन चत्वादिकं कृत्वा तकारः अपि श्रूयते। उत्थः नाम कथं तत्र सकारस्य तकारः जातः इति एषा प्रक्रिया सन्धिप्रकरणे यथा उदस्थास्तम्भः पूर्वस्य इत्यत्र उत्थानमिति पठ्यते खलु तद्वदेव अस्ति, नूतनं कार्यं नास्ति। अतः आखूनाम् उत्थः नाम आखूनाम् उत्थानम् इत्येव अर्थः। अतः क्वचित् भावार्थे सुप्युपपदे स्था धातोः कप् प्रत्ययः भवतु, एतदर्थं योगविभागद्वारा आरब्धं द्वितीयं सूत्रं स्थः इति तस्य प्रयोजनम् अस्ति मान्यः इति अर्थः अत्र अवगन्तव्यः। ज्ञायते वा मान्यः? आमाचार्य। उत्तमं। तर्हि इतः अग्रे वयम् अग्रिमकक्षायां पठामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
आम्। ॐ विश्वानि देव सवितर्तुरितानि परासुवा यद्भद्रं तन्न आसुवा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् रौद्रारहन्ती गणैर्मुन्नैर्महर्षिभिर्हृदिमन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तु त्रिपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायगुरुभ्यो नमः गुरुभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अस्माकं क्रमे एषः त्रयोविंशः पाठः पूर्वकृतन्तप्रकरणस्य सम्पन्नतामगात् अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। नमस्कारः। नमस्कारः।